विघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरोत्मिजं वन्दे शुकदातं तपोनिधि व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय सुप्ताय नित्याय परमात्मने तदैकरूपरूपाय विष्णवे प्रभविष्णवे ॐ विष्णवे प्रभविष्णवे श्रीवैशम्पाय नैवाच शुक्लादत्मानशेषेण ब्राह्मणानि तत्र च युधिष्ठिरस्वान्तनवं पुनरेवाप्यभाषत श्रीयुधिष्ठिरयुवाच किमेकं दैवतं लोके किं पापेकं परायणं स्तुवन्तः कं कमच्छन्तः को धर्म सर्वधर्माणां अतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीभीष्मयुवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषशततोदितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्त्वा नमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवः एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षस्तवैरस्येन रसदा परमं यो महते जगत् परमं यो महत्तपः परमं यो महत्तपः परमं यो परायणं पवित्राणां जो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो यत्यविदा यतः सर्वाणि भूतानि भवन्त्यानि युगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं विष्णुपापभयापः यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिविपरिकेतानि तानि पश्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः तन्दुरुष्टुप् तदा देवो भगवान् देवकीसुतः अमृतं शुद्धबहुबीजं शक्तिर्देवकीनन्दकः कुसमातृदेवतस्य शान्तिर्देवी नियुज्यते विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णु दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवद् अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्धो भानुरिति बीजं देवकी नन्दन षष्ठेति शक्तिः उद्भवो शोभनो देव इति परमो मन्दरः शङ्करनन्दकी शक्तीति कीलकं शाङ्कदन्वा कदाकर इति यष्टं सामक सामीति कवसम् आनन्दं परब्रह्मेति योनिः दुदशदर्शन काल इति दिक्पन्तः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णु प्रत्यर्थे समुक्तभावजपे योगः ध्यानं क्षीरोदन्वप्रदेशे स्तुतिमणिविलसत्सैकतेर्मौक्तिकानां मालाकुप्तासनस्तस्फटिकमण्डितैर्मण्डिताङ्गः सुप्रेरप्रेरदप्रेरुपरिविरतितैर्मुक्तपीयूषवश्री आनन्दीन पुण्यधरितनलाकृतनलचङ्गपाणिर्मुकुन्दः भूपादव्यस्य नाभिर्वियदसरचन्द्रसूर्यसनेत्रे कर्णावासशिरोद्यो मुखमुखिदगन सर्वस्वेमपि ध्यानम् विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतभृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषसाक्षी श्रेष्ठन्योऽप्येव च योगो योगविनाम्नेता प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमा केशव पुरुषोत्तमः सर्वशिवस्तानत् बोधादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शंभुरादित्य पुष्कराक्षो महातुरः स्वयंभू शंभुरादित्य पुष्कराक्षो महातुरः अमोघ पुंडरीकाक्षो पवित्रं मंगलं ईशान प्राणद प्राणो श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रम अनुत्तमो दुरातिष्ठ कृतज्ञकृतिरात्मवान् सुरेश शरणं चर्म सुरेधा प्रजा अगस्संवत्सरो व्याल कृतिरात्मवान्